श्री सीताराम। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत् संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणामाचार्य महती चमूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दुष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरोजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टा ये तान्निबोध द्विजोत्तम नायका मम सैन्यस्य सन्न्यातं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विद्मे तेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथाभागं वस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयं हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च प्रणवानः कौमुखाः सहसेवाभयहन्यन्त सशब्दस्तु मुलौभवत्। ततः श्वेतैर्हयैर्युक्ते महती सयन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दुष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः। द्रुपदौ द्रौपदेयाश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक्। सघोषो धातराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलौ व्यनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते। अर्जुनोवाच सैन्योरुभयो मध्ये रथं स्थाप्य मेच्चयुत् यावदेतान् निरीक्षेऽहं योद्धुकामनावस्थितान् कैमेया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्सयमानान् वीक्षेऽहं या एतत्तु समागताः। धातराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सैन्योरुभयो मध्ये स्थापयित्वा रथोत्तमः। भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति। तत्त्वा पश्यत् स्थितान् पार्थः पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वशुशवान् स्वहदश्चैव सैन्योरुभयोरपि तान् समीक्ष्य स कौन्तेय
सर्वान् बन्धूनवस्थितान् कृपया पवयाविष्टो विषीदन्निदं ब्रवीत्। अर्जुनोवाच दुष्टवेनं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संवत्सस्ते हस्तात्वकच्वैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वधनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगः सुखानि च त इमेव स्थिता युद्धे प्राणांस्त्यक्त्वा धनानि च आचार्याः पितरः पुत्रास्तथैव च पितामहाः मातुलाश्वशुश्राः पुत्राः श्यालः सम्बन्धिनस्तथा एतान्न हन्तुम् इच्छामि घनतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महि कृते निहत्य धातराष्ट्रान्न का प्रीतिः स जनार्दन पापमेवाश्रयदेयेदस्मान् हत्वैतानाततायिनः तस्मान्हा वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्येते न पश्यन्ति लोभोपहत चेतसः कुलशयकृतं दोषं मृत्युदोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलशयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलशये प्रणश्यन्ति कुलधर्मः सनातनः धर्मेणस्ते कुलं कृत्सन्मधर्मोऽभिभवत्ययुत् अधर्माभिभवात् कृष्ण प्रदूषयन्ति कुलस्तुयः स्त्रीषु दुष्टाशु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायेव कुलघ्राणानां कुलस्य च पतन्ति पित्रो येषां लुप्तपिण्डोदक्रियाः दोषवेतः कुलघ्राणानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशोष्यम् अहो बत् महत्पापं कर्तुं व्यवसिता वयं यद्वाज्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि मां प्रतिकारमशस्त्वं शस्त्रपाणयः धातराष्ट्रगणे हन्युस्तन्मयि क्षेमतरं भवेत्। अर्जुनोवाच एवमुक्त्वार्जुनः सांख्यै रथोपस्थ उपाविशत् विसृज्य स सर्वं चापं शोकसंविघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ द्वितीयोऽध्यायः। सञ्जय उवाच तं तथा कृपयाविष्टं शूर्पणखाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकशमलमिदं विस्मयसमुपस्थितम् अनार्यजुष्टं स्वर्ग्यं कीर्तिकरमर्जुन क्लैब्यं मा समगमः पातु नैतत्त्वयुपपद्यते शुद्धं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुनोवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन।
गौन् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यं पीह लोके हत्वात् कामास्तु निगोनिहैव भुञ्जीय भोगान् उदपग्दिधान् न च दिग्मः कवतन्नौ कवियो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जीजीविषाम स्तेव स्थितः प्रमुखे धातराष्ट्रा कार्पण्यदोषोपहत्स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्संशयान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शादि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्याद् यच्छोक्षणमिन्द्रियाणाम् एवाप्य भूमावस्पत्नमुद्ध्वं राज्यं सुराणामपि चाधिपत्यम् संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्सय इति गोविन्द मुक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सैन्योरुभयो मध्ये विषिदन्तमिदं वचः श्रीभगवानुवाच अशोच्यान् वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनश्च नानुशोचन्ति पंडिताः न त्वेवाहं जातुनासन्न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिधीरस्तत्तु न मुह्यति मत्वा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तांस्ततितिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषसभ समदुःखसुखं धीरं सोमुत्तवाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽस्त्वन्योत्स्य तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हसि अन्तवन्त इमे देहा नित्यस्योक्ताश्च वीरिणः अनाशीनोपमेयस्य तस्माद्युद्धस्व भारत या एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूय अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं च एनं जमव्ययं कथं स पुरुषः पार्थ कं धातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं दयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयं दाह्योऽयं क्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुचलोऽयं सनातनः अव्यक्तोऽयं चिन्तयोऽयं विकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मनसैमुतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यो ध्रुवं जन्म तस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन्माश्चर्यवद् वदति तथैव चान्यः
वच्चैन्मन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यं वध्योऽयं देहे सर्वस्य भावत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मपि चावेक्ष्य न विकम्पितुमर्हसि धर्मयादिं दुर्दाच्छ्रेयोऽन्यत्र शत्रुयस्य न विद्यते यदृच्छया चोपन्नं स्वर्गद्वारं पावृतं सुखिनः शत्रुयाः पार्थो लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापं वाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मन्स्यन्ते स्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्त्वसामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः समदुःखे समकृत्वा लाभालाभौ जयाजयो ततो युद्धाय युजस्व नैवं पापं वाप्स्यसि एषा ते विहिता सांख्यै बुद्धिर्योगे त्विमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपस्य धर्मस्य त्वायते महतो भयात् व्यवसायात्मिका बुद्धि वेके है कुनंदन बहुशाखा हयन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्तय विपश्चितः वेदवादवतः पात नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया पृहच्चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्वे गुण्यविषया वेदा निस्त्वैगुणयो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थौ नु योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूमो ते संगोस्त्वकर्मणि योगस्तः कुरु कर्माणि संगन्त्यकत्वा धनञ्जय सिद्धय सिद्धयोः समो भूत्वा समत्वं योग उच्यते दोवेन ह्यवं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणं विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युजस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त यत् नामयम् यदा ते मोहकलीलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोत्रयस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगं वाप्स्यसि अर्जुनोवाच स्थितप्रज्ञस्य का भाषा समाधिकस्थस्य केशव सिद्धिः किं प्रभाषेत किमासीत व्रजेत किम् प्रजहाति यदा कामान् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगताम् आत्मवन्येवात्मना पुस्तुस्तस्थितप्रज्ञस्तदोच्यते दुःखेष्वनुदिग्नमनः सुखेषु विगतस्पृहः वीतरागभयक्रोधस्थितिर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्प्राप्य शुभाशुभं
नाभिनन्दन्ति न द्वेष्टि न तस्य प्रज्ञा प्रतिष्ठिता यदा संहवते चायं कुर्मोन्गान्नेव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषयान् विनिवर्तन्ते निवाहावस्य देहिनः वस्वर्जं रसोपस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् सम्मतिविभ्रमः सम्मतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष वियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैव विधेयात्मा प्रसादं धिगच्छति प्रसादे सर्वदुःखानां हानिवस्योपजायते प्रसन्नचेतसो हयाशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर्शान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हवति प्रज्ञां वायुर्नावमिवम्भसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्या जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूयमानं चलपतिष्ठं समुद्रमापस्पविष्यन्ति यद्वत् तद्वत् कामायं प्रविश्यन्ति सर्वे स शान्तिं माप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिं धिगच्छति एषा ब्रह्म स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वास्यां मन्तकालेऽपि ब्रह्मनिर्वाणं गच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच जयायसि चेत कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामीश्वरेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठय कर्मकृत् कार्यये ह्यवशः कर्म सर्वः प्रकृतिर्जैवगुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियकर्मयोगमसक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि जाते न प्रसिद्धयेद कर्मणः यज्जार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचरः सह यज्जस्पजस्वष्ट्वा प्रोवाच प्रजापतिः अनेन प्रसविष्यध्यमेष योस्त्विष्ट कामधुक् देवान् भावयता नेन ते देवा भावयन्तु वः
परस्परं भावयन्तश्रेयः परमं वाप्स्यस्थ। स्तान् भोगान् हि वो देवा दासयन्ते यज्ञभाविताः तैव दत्तान् प्रदायेभ्यो यो भुङ्क्ते स्तेन एव सः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वधं पापा ये पचन्त यात् कर्मणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्सम्भवः पर्जन्यात् पर्जन्यादन्नसम्भवः यज्जाद्भवति पर्जन्यो यज्जः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विधि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञै प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अधायुन्विन्द्रियारामो मोघं पार्थ सजीवति। यस्त्वात्मर्तिवेव स्यादात्मतुप्तश्च मानवः आत्मन्येव स सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनातो न कृतेनेह न कश्चन न चास्य सर्वभूतेषु कश्चिद्व्यापाश्रयः। तस्मादसक्तस्तततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मण्यैव हि संसिद्धिमास्थिता जनकादयः लोकसङ्गहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तं वाप्तव्यं वर्त एव च कर्मणि। यदि ह्यहं न वर्तयं जातु कर्मण्यतन्द्रितः मम वर्तमानो वर्तन्ते मनुष्याः पार्थ सर्वशः। उत्सीदेयुर्विमे लोका न कुर्यां कर्म चेदहं संकरस्य च कर्ता स्यामुपहन्यामिमाः प्रजाः। सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा चिकीर्षलोकोऽसङ्गहं न बुद्धिभेदं जनयेद् ज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। प्रकृतिक्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमीति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्सन् विदौ मदान् कृत्सन् न विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युधस्व विगतज्वरः। ये मे मतमिदं नित्यं नुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये त्वेदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढात् स्थान विद्धि न स्थान चेतसः। सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयोर्नवशमागच्छेतौ यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः।
अर्जुनोवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धयेनामिह व्ययिणम् धूमेनां व्रियते वह्निं धूमेनां व्रियते वह्निः यथादर्शो मलेन च यतो बलेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणाचलेन या इन्द्रियाणि मनोबुद्धिर्यस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात्मिन्द्रियाण्यादौ नियम्य भवतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धिस्परतस्तु सः एवं बुद्धिः परं बुद्धवा संस्तभ्यात्मानमात्मनः जहिषत्वं महाबाहो कामरूपं दुरासदम्। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। ओम श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनोवीक्ष्य कविब्रवीत् एवं परम्परा प्राप्तमिमं राजर्षयो विदुः स कालेनेह महता योगो नष्टः परन्तप स एवायं मया तेद्यं योगं प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं एतदुत्तमम्। अर्जुनोवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्न्यवयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवात्मयात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् पवित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति स्वोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तान् तथैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्धय कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् किं कर्मेति कव्योऽप्यत्तमोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षयसे शुभात् कर्मणो ह्यपि बोद्धव्यं न च विकर्मणः
अकर्मणश्च बोधवयं गहना कर्मणो गतिः कर्मण्यकर्मः पश्येद कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तकृत् सन् कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तौ निवासयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निवासो यत्चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नापनोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समस्सिद्धावसिद्धौ च कृत्वापि न निबध्यते गत्सङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मणेव तेन गन्तव्यं ब्रह्मणकर्म समाधिनाः दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नवपरे यज्ञं यज्ञेनैव वोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादि विषयान्यन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमं योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्याया यज्ञाश्च यतयः अपाने जुह्वति प्राणं प्राणेपानं तथा परे प्राणापानगति उदद्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति स विप्रियेते यज्ञविदो यज्ञशपित कल्मषाः यज्ञशिष्टामृतभुजौ यान्ति ब्रह्म सनातनं नायं लोकोस्तस्य यज्ञस्य कुतोऽन्यः सत्तमा एवं बहुविधा यज्ञा विदता ब्रह्मणौ मुखे कर्मजान् विधितान् सर्वान्नैवं ज्ञात्वा विमोक्ष्यसे स्वयान् द्रव्यमयाद्यज्ञान यज्ञः पवन्तपः सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विधिप्रणिपातेन परिप्रश्नेन सेवया उपदेशयन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्जात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन भूतान्यशेषेण द्वक्षयस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वं ज्ञानपलवेनैव वचनं सन्तविष्यसि यथेधांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धिः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः सयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिं जीवेनाधिगच्छति अजश्चाश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हस्तं ज्ञानासिनात्मनः चित्वैनं संशयं योगमातिष्ठोतिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यासयोगो नाम चतुर्थोऽध्यायः।
ॐ श्री परमात्मने नमः। अथ पञ्चमोऽध्यायः। अर्जुनोवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयस्करावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। जेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकं प्याश्रितः सम्यक् गुणभ्यो विन्दते फलम्। यत् सांख्यैव प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुं योगतः योगयुक्तो मुनिर्ब्रह्म न चीवेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैवं किञ्चित् करोमीति युक्तो मन्येत तत्त्वतः पश्यन् शृण्वन् स्पृशन् दृङ्घन् गच्छन् स्वपन् श्वसन् पुलपन् विसृजन् गृहणं निमिषं मिशनपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गन्त्य कृत्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्धया केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गन्त्य कृत्वात्मशुद्धये। तत् युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नद्वारे पुरे देहि नैव कुर्वन्न कार्यन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तज्ज्ञानं येषां नाशित्मात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानं तन्मानस्तन्निष्ठात् तत्परायणाः गच्छन्तय पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्रह्मणे गविहस्तिनि शुनि चैव शैपाके श्वपाके च पंडिताः समदर्शिनः। इहेव तैव जितस्सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः। न प्रहस्येत्प्रियं प्राप्य नोद्विज्येत् प्राप्य चाप्रियं स्थिरबुद्धिर्सम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शेष्वसक्तात्मा विन्दयात्मनि सत् यत् सुखं सः ब्रह्मयोगयुक्तात्मा सुखं क्षयमश्नुते। ये हि संस्पर्शजा भोगा दुःखयोन य एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधाः। शक्नोति हैव यः सोढुं पक्षवीरं विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। यो अन्तः सुखोऽन्तरात् तथान्तर्ज्योतिरेव यः। यो अन्तः सुखोऽन्तरावामस्तथान्तर्ज्योतिर्यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। यो अन्तः सुखोऽन्तरावामस्तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणमुषयः छिन्नद्वेधा यतात्मानः सर्वभूतहितैवताः।
कामक्रोधवियुक्तात्मा वियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बाह्यांश्च शुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यजतप्सां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्याय। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी न च निरग्निर्चाक्रियः यं सन्न्यासमिति प्राहुर्योगं तं विधि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुक्षो मुनिर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हि निन्द्रियार्थेषु न कर्मस्वनुष्यजते सर्वसंकल्प सन्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानं वसादयेत् आत्मैव ह्यात्मनो बन्धुरात्मैव विपुरात्मनः बन्धुरात्मनस्तस्य येनात्मैव वात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाशमकाश्चनः सुहन्मित्रायुदासीन मध्यस्थ द्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततमात्मानं रहसि स्थितः एकाकी यच्चित्तात्मा निवास्यपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमनात्मनः नात्युच्छ्रित्वं नातिनीचं चैलाजिन् कुशोत्तरम् तत्त्वैकाग्रं मनः कृत्वा यच्चित्तेन्द्रियक्रियः उपविश्ययाने युञ्जयाद्योगमनात्मविशुद्धये समं काष्काय शिवग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारिवर्ते स्थितः मनः संयम्य मच्चित्तौ युक्त आसीत् मत्परः युजन्नैवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मतः दिगच्छति नात्यश्नतस्तु योगोस्ति न चैकान्तमनश्नतः न चाति स्वपनशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वपनावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तमात्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नैङ्गते सोपमा स्मृतः
योगिनो यत् चित्तस्य युञ्जतो योगमात्मनः यत्तोपरमते चित्तं निरुद्धं योगसेवया यत् चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यतद्बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्तु न चैवायं स्थितश्चलति तत्त्वतः यं लभद्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितौ न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोगवियोगं योगसञ्जितं स निश्चयेन योक्तव्यो योगो निर्विण्णा चेतसा संकल्प भगवान् कामांस्त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनै उपरमेद्बुद्धया धुरीगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चलमस्थिरं तत्स्ततो नियम्येतदात्मन्येव वशं नयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतकल्मषं युजन्नैवं सदात्मानं योगी विगतकल्मषः सुखेन बाह्यस्पर्शं मत्यन्तं ब्रह्म युजन्नैवं तत्सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शमत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपयेन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुनोवाच योऽयं योगस्त्वया प्रोक्तः सामयेन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गुह्यते असंशयतात्मना योगो दुष्प्राप्य इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुनोवाच अयतिश्वधयोपेतो योगाञ्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कश्चिन्नो भयविभ्रष्टच्छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेतुं हस्य शेषतः त्वदन्यसंशयस्य चेत्ता न योपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् तश्चद्दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् नोष्यित्वा शाश्वतिः समाः शुचिनां श्रीमन्तां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम्
एतद्धि दुर्लभतमं लोके जन्म यदीदृशम् तत्त्वतं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरन्दनम् पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नात् यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुनः योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयोगो नाम षष्ठोऽध्यायः। जय श्री सीताराम। इसके बाद के 7वें अध्याय से फिर शुरू करेंगे। श्री सीताराम।